अनुच्छेदः 340 इत्युक्ते 343 संविधानस्य 343 आर्टिकल मध्ये उल्लिखिता अस्ति अस्माकं देशस्य राजभाषा हिंदी भवेत्। द्वितीयं च अस्माकं लिपि तस्य लिपि पुनश्च देवनागरी भवेत्। एवं प्रकारेण तत्र नियमः अस्ति। राष्ट्रभाषा नास्ति कापि भाषा, यतोहि राष्ट्रभाषा केचन वदन्ति राष्ट्रभाषा हिंदी इति, किन्तु राष्ट्रभाषा हिंदी नास्ति, राजभाषा अस्माकं हिंदी अस्ति। तदपि कुत्र लिखितमस्ति? अनुच्छेद 343 मध्ये एव। बहु विमर्शात् परमेव 14 सेप्टेम्बर् 1949 तमवर्षे एव सर्वकारः अर्थात् संविधाने उल्लिखितः भवति यत् अस्माकं देशस्य राजभाषा हिंदी भवेत्, पुनश्च तत्र लिपि अपि देवनागरी लिपि भवेत्। अनन्तरं चर्चां कुर्मः हिन्दीभाषायाः सृष्टिः कथं भवति, कस्मात् भाषातः आगच्छति, एते सर्वे भिन्नविषयाः। अतः एव 14 सेप्टेम्बर् एव हिंदी दिवसस्य एव पालनं भवति। प्रश्न कदाचित् सामान्य प्रश्नरूपेण आगन्तुम् अर्हति जीके मध्ये, हिंदी दिवसस्य पालनं कदा भवति इति। तत्र भवन्तः लेखितुम् अर्हन्ति हिंदी दिवस 14 सेप्टेम्बर् तमेव नाम। पुनश्च राजभाषारूपेण हिंदी आसीत्, किन्तु तत्र 343(1), 343(2), ते 3 एवं प्रकारेण बिन्दुत्रयं तत्र उल्लिखितः अस्ति। तेषां विषये अपि किञ्चित् स्पष्टतां करोमि। परवर्ती समये दृष्टवन्तः यदि राजभाषा हिंदी भवति तत्र किं कारणं भवति? प्रत्येकराज्ये अपि सर्वे जनाः हिंदी न जानन्ति, अतः कार्यक्षेत्रे कदाचित् समस्या भवति। अतः 1965 तमवर्षे संविधान 343(1) मध्ये ते उल्लेखं कृतवन्तः यत् कार्यकारी, न्यायिक, पुनश्च व्यवस्थापक अर्थात् ऑफिशियल लेटर प्रदानार्थं, पुनश्च न्यायालयेषु, पुनश्च अन्यक्षेत्रेषु का भाषा व्यवहरितुं भवति संभवति न आङ्ग्लभाषा। नाम संविधान अर्थात् संसदे विधानसभा मध्येषु, पुनश्च अस्माकं न्यायपालिकासु अर्थात् उच्चतम न्यायालय, सर्वोच्च न्यायालय, पुनश्च राजकीय पत्र प्रदान समये वयम् आङ्ग्लभाषां व्यवहर्तुं नाम शक्नुमः एवं विचिन्त्य एव 343(1) मध्ये एव तत्र उल्लिखितः अस्ति। 1 नास्ति, अत्र 2 भवति एव, 343(2) मध्ये एव उल्लिखितः अस्ति। पुनश्च तृतीये पुनश्च उल्लिखितः अस्ति यत् आवश्यकसमये एतद् भागं राष्ट्रपतिद्वारा अपि उच्छेदं भवितुमपि अर्हति। अग्रिमबिन्दुः अस्ति, एकवारं पश्यन्तु। अनुच्छेदे अस्माकं प्रायः 22 अनुच्छेदे अस्माकं 22 भाषाणां विषये एव उल्लिखितः अस्ति। तत्र अस्माकं शास्त्रीयभाषारूपेण संस्कृतम् अस्ति, ओडिया अस्ति, हिंदी अस्ति, एवं प्रकारेण 22 भाषाः तत्र एव सन्ति। कश्चन महत्त्वपूर्णभागः एतद् भवति, किञ्चित् स्मरणे स्थापयन्तु। अहमपि एतस्य PDF अपि प्रेषयामि। एतत् पश्यन्तु भवन्तः, अस्माकं विश्वस्य भाषा, एतत् विश्वस्य भाषा भवति एव। अधोभागे अपि उल्लिखितः अस्ति। इंडो यूरोपियन प्रारम्भिकसमये पश्यन्तु, सबुजवर्णेन यद् अस्ति एतत् 45% अस्ति एव इंडो यूरोपियन अर्थात् भारत यूरोपीय भाषाणां क्षमता अधिका अस्ति एव। 45% जनाः वदन्ति। तदुपरान्त 22% जनाः वदन्ति सिंगो टिवानी इति भाषाम्। अतः यदि वदामः चेत् सम्पूर्ण विश्वे भारत यूरोपीय देशानां याः भाषाः सन्ति तेषां प्रभावः अधिकः अस्ति। तदुपरान्त अन्याः भाषाः सन्ति, अत्र भवन्तः द्रष्टुम् अर्हन्ति। एतत् पश्यन्तु भवन्तः, एतद् भवति विश्व मेप् भवति। अत्र 5 महाद्वीपः अथवा 5 महादेशाः सन्ति। यथा एतद् भवति अमेरिका देशस्य भाषा भवति उत्तर अमेरिका, दक्षिण अमेरिका। तदुपरान्त एतद् भवति आफ्रिका। पुनश्च एतत् भागः अस्माकं भवति यूरोप एशिया। यत् वयं वदामः एशिया इत्युक्ते भारतं तत्र बोधयति। एतत् क्रमाङ्क प्रथम इति लिखतु। क्षणमेकम्। एतत् प्रथम भवति, एतद् भवति अमेरिका, उत्तर अमेरिका, दक्षिण अमेरिका, आफ्रिका, तदुपरान्त यूरोप पुनश्च एशिया। एतेषां मेलनेन अर्थात् भारतीय यूरोपीय भाषा परिवारस्य सृष्टिः भवति। अन्ते अस्ति एव ऑस्ट्रेलिया, त्यजतु एव। अत्र किञ्चित् वयं ध्यानं दद्मः। एतद् अस्माकं मेप् मध्ये भवन्तः पश्यन्तु। भारतीय यूरोपीय भाषाः अत्र एव सन्ति। एतद् भवति भारतस्य भाषाः, भारतस्य देशे एतावदेव आसीत्, अतः भारतदेशः एतद् भवति भारतीय यूरोपीय भाषा। एतेषु स्थानेषु यत्र सब ब्लू कलर अस्ति एव, कृष्णवर्ण अस्ति, तत्र भारतीय भाषाः प्रचलिताः सन्ति। अन्यत्र अत्र भवन्तः द्रष्टुमर्हन्ति, अत्र यूरोपीय भाषाः एव प्रचलिताः सन्ति एव अधिकाधिक। अस्तु,
अग्रे एतद् काः भारतीयभाषाः सन्ति, भारतीय यूरोपीय भाषाणाम् उत्पत्ति कुतः भवति तेषां विषये किञ्चित् चर्चां कुर्मः। भारोपीय भाषा परिवारम् एकवारं पश्यन्तु। भारोपीय भाषा परिवारस्य भागद्वयं भवति। एकः भागः भवति शतं वर्गः, अपरः भागः भवति घण्टं वर्गः एव। भागद्वयम् अत्रापि भवन्तः पुनरेकवारं मानचित्रं पश्यन्तु। ब्लू कलर् यत् अस्ति तदेकं भवति शतं वर्गः इति चिन्तयन्तु, घण्टं भागः इति चिन्तयन्तु। अत्र भागद्वयस्य एव अधिकाधिकप्रभावः अस्ति एव। अग्रे पश्यन्तु, शतं वर्गमध्ये के सन्ति? भारतीय ईरानी शाखा अस्ति। शतं वर्गमध्ये भारतीय ईरानी शाखा अस्ति। भारतीय ईरानी मध्ये के सन्ति? ईरानी शाखा मध्ये ईरानी शाखा मध्ये अपि तत्रापि विच्छेदः अस्ति। ईरानी शाखा पुनश्च यूटानिक शाखा, प्राचीन फार्सी, आधुनिक फार्सी एवं प्रकारेण सन्ति। परवर्ती काले भारतीय शाखा इति रूपेण अपि भिन्नः वर्गः अस्ति। भारतीय भाषा विषये अग्रे पश्यामः। केण्टं वर्गः त्रिषु भागेषु विभक्तः। कैलेटिक शाखा, ग्रीक शाखा, पुनश्च इटालिक शाखा। कैलेटिक शाखाया विभाजद्वयं जर्मनी भाषा पुनश्च इंग्रजी भाषा वा इंग्रजी शाखा अस्ति। पुनश्च एकवारं स्पष्टतया भवन्तः पश्यन्तु कथमस्ति। भारतीय भाषा परिवारस्य भागद्वयं भवति। भारतीय भाषा परिवारस्य एकः भागः भवति शतं वर्गः, अन्य एकः भागः अस्ति घण्टं वर्गः इति। तत्र शतं भागे के आगच्छति? भारतीय ईरानी शाखा। भारतीय ईरानी शाखा आगच्छति। तदपि भागद्वयं भवति। एकः अस्ति ईरानी शाखा, अन्य एकः अस्ति भारतीय शाखा। ईरानी शाखा मध्ये ट्यूनाटिक शाखा, प्राचीन फार्सी, आधुनिक फार्सी भाषा आगच्छति एकस्मिन् भागे। अन्यस्मिन् भागे पश्यन्तु, कैलेटिक शाखा मध्ये आगच्छति। केण्टं वर्ग मध्ये पश्यन्तु, कैलेटिक शाखा आगच्छति, ग्रीक शाखा आगच्छति, इटालिक शाखा। इटालिक शाखा इत्युक्ते इटाली जनानां भाषा, ग्रीक अर्थात ग्रीक जनानां भाषा। कैलेक्टिक शाखा मध्ये जर्मनी भाषा आगच्छति, पुनश्च इंग्रजी भाषा आगच्छति। इदानीं भारतीय विषये किञ्चित् पश्यामः एव। भारतीय भाषा अपि अर्थात भारतीय भाषावर्गस्य अपि भागद्वयं तत्र भवति। सम्पूर्ण भारतमत्र पश्यन्तु। सम्पूर्ण भारतं वर्षमत्र भवन्तः किञ्चित् द्रष्टुमर्हन्ति। किञ्चित् क्षणम् एकं जूम् कारयित्वा दर्शयामि। पश्यन्तु, अत्र सम्पूर्ण भारतवर्षे अत्र एका भाषा प्रचलति एव। अत्र भवन्तः द्रष्टुमर्हन्ति। प्रायतः अखण्डभारतं वयं वक्तुं शक्नुमः एव। इदानीन्तनभारतं यदि चर्चयामः चेत् एतद् भागः भवति एव, एतावत् एव भवति एव। अतः सम्पूर्णभारतवर्षे किम् आसीत्? प्राय अधिकाधिकः एकः समानरूपकः वर्णः अस्ति। अन्ये क्षेत्रेषु यथा अत्र भवन्तः द्रष्टुमर्हन्ति, अत्र सम्पूर्ण अन्यक्षेत्रेषु अर्थात् अधिकाधिक ब्लू वर्णः अस्ति, अन्य एकः भागः व्हाइट अस्ति। तस्य कारणं किम् अस्ति? तद् भारतीयभाषावर्गं यदा पश्यन्ति तत्र ज्ञातुं पारयन्ति। अधिकाधिकस्थानेषु आर्यभाषा प्रचलति, केषुचित् स्थानेषु द्राविडभाषा प्रचलति। यत्र अधिकाधिकः ब्लू वर्णः आसीत्, एकवारं भवन्तः अपि पौज् कृत्वा अपि द्रष्टुमर्हन्ति। इत्युक्ते पुनरेकवारं दर्शयामि। एतेषु स्थानेषु अधिकाधिकः, एतेषु स्थानेषु यत्र यत्र अधिकाधिक ब्लू वर्णः अस्ति अत्र आर्यभाषा प्रचलति। यत्र धवलवर्णः अस्ति नाम अत्र अधिकाधिकः नाम अस्माकम् आर्यभाषायाः प्रचलनम् अस्ति। यदि वदामः चेत् अत्र का भाषा प्रचलति? यत्र धवलवर्णः अस्ति, यत्र धवलवर्णः अर्थात् एतस्मिन् स्थाने भवन्तः द्रष्टुमर्हन्ति यत्र अधिकाधिक द्राविडभाषायाः प्रयोगः भवति। द्राविडभाषा अधोभागे अस्ति। अधोभागे के अस्माकं राज्यानि सन्ति इत्युक्ते अत्र अधिकाधिक द्राविडभाषा मध्ये अत्र कर्णाटकः, पुनश्च क्षम्यतां तमिल्नाडु, कर्णाटकः, केरल, आन्ध्रप्रदेश। एतेषु स्थानेषु नाम एतद् भागं भवति अस्माकं द्राविडभागः एव। सम्पूर्णभागः अस्माकं भवति आर्यभागः। लघुभागः अन्तिमभागः एव द्राविडभागः भवति। द्राविडराज्यानि एव भवन्तः स्मरन्ति। द्राविड इत्युक्ते अत्र आगच्छति केरल, तमिल्नाडु, कर्णाटक, आन्ध्रप्रदेश। अत्र द्राविडभाषा प्रचलति। अन्य सम्पूर्णभारते आर्यभाषा प्रचलति। द्राविडभाषा विषये एकवारं पश्यन्तु। तेलुगुभाषा आन्ध्रप्रदेश, पुनश्च तेलङ्गाना। तमिलभाषा तमिल्नाडु, यत्र चेन्नै नगरम् इति वदामः। कन्नड कर्णाटकः, मलयालं केरलः।
अर्थात् अस्माकं भारतवर्षस्य अन्तिमभागः भवति द्राविडराज्यानामेव तत्र आधिपत्यम् आसीत्, अतः तेषां भाषा आसीत् द्राविडभाषा। अग्रे अपि पश्यन्तु आर्यभाषा का के भवन्ति, उत्तरीयः, पूर्वीय, पश्चिमीय। अर्थात् उत्तरीयभागे हिंदी, पूर्वभागे बंगाल, ओडिया, असमिया, अहमिया, पश्चिमभागे गुजरात, महाराष्ट्री। एकवारम् एतद् स्मरणे स्थापयन्तु, अहं मैप् मध्ये दर्शयामि एकवारं पूर्व पश्चिम किञ्चित् स्पष्टतां करोमि एव। क्षणमेकम्, अत्र भवन्तः द्रष्टुमर्हन्ति एव, एतत् मैप् अस्ति एव अस्माकम्। अधोभागः अस्माकम् अस्ति, एतत्तु द्राविडानां राजूति आसीत्। अतः अत्र पूर्वभागः आसीत् एतदेव, यत्र बंगाल, ओडिशा, आसाम एते आगच्छन्ति। अतः बंगालीजनानां भाषा आसीत् बंगाली भाषा, ओडिया जनानां भाषा आसीत् ओडिया भाषा, असमी प्रदेशीय जनानां भाषा आसीत् अहमिया भाषा। एते सर्वे आर्यभाषायाः अन्तर्भुक्ताः सन्ति। अत्र भवन्तः द्रष्टुमर्हन्ति उत्तरभारत, जम्मू काश्मीर, देहली, पंजाब एते सर्वे उत्तरभारते आगच्छन्ति। अतः तेषां भाषा अपि आर्यभाषायाः अन्तर्भुक्ता भवति। अन्ते अत्र पंजाब पश्चिमभागः यत् अस्ति अस्माकं, पश्चिमभागे अस्माकं गुजराती, मराठी अर्थात् एतद् भागद्वयम्। अत्र गुजरात प्रदेशः अस्ति, पुनश्च अत्र गुजरात प्रदेशः अस्ति, द्वितीयं च अत्र गुजरात प्रदेशः वर्तते, अत्र महाराष्ट्र प्रदेशः अस्ति। अत्र गुजराती, मराठी पश्चिमभागे, पूर्वभागे अत्र काश्मीरी, हिंदी एताः भाषा आसन्। अत्र ओडिया, बंगाली एताः भाषा पूर्वभागे आसीत् एव। अधो दक्षिणभागे द्राविडभाषा एव प्रचलन्ती आसीत् एव। अतः वक्तुं शक्नुमः एव भारतीयभाषा अपि द्विषु भागेषु विभक्तः, एका अस्ति आर्यभाषा, अन्य एका अस्ति द्राविडभाषा। आर्यभाषा सम्पूर्ण पूर्व, पश्चिम, उत्तर भारतस्य भाषाः, द्राविडभाषा केवलं द्राविड अर्थात् दक्षिणभारतस्य भाषाः एव। अग्रे एतस्य PDF अपि भवन्तः प्राप्स्यन्ते, अत्रापि संशयः नास्ति एव। भारतीयभाषाणाम् एव उद्गमविषये किञ्चित् सामान्यरूपेण अत्र वदामि। भारतीयभाषाः उद्गम एवं प्रकारेण भवति। वैदिकसंस्कृतं प्रारम्भिकसमये आसीत्। यदि इतिहासं भवन्तः पठन्ति चेत् तदुपरान्त उत्तरीयबौद्धिक अर्थात् लौकिकसंस्कृतम् आगच्छति, अर्थात् लौकिकसंस्कृतभाषा भवति। परवर्तिकाले प्राकृतं पुनश्च साहित्यिकसंस्कृतम् अर्थात् इत्युक्ते वर्तमानकालिकसंस्कृतं भवति। प्राकृतभाषायाः एतत् एकस्मिन् एव चित्रमस्ति, यत्र पैशाची, प्राकृतं, पैशाची, अपभ्रंश, लहन्दा, कश्मीर अर्थात् उत्तरभारतस्य यत् भाषा अस्ति कश्मीरी भाषा, एतस्य मूलभाषा प्राकृतम् आसीत्। पैशाची प्राकृतम् इति तस्य मूलमेव आसीत् एव। परवर्ती समये शैरसेनी प्राकृतं पुनश्च शैरसेनी अपभ्रंश एतेषां विषये अग्रे अस्ति। ओडियाभाषायाः पुनश्च मराठीभाषा किञ्चित् पश्यामः एव। ओडियाभाषा इत्युक्ते अत्र अस्ति पूर्वभारतस्य भाषा एव। पूर्वभारतीयभाषाणाम् उत्पत्तिः कथम् अभवत्, प्राकृतात् आगच्छति मागधी प्राकृतं, पुनश्च मागधी अपभ्रंशः, तदुपरान्त बंगाल एव, पुनश्च बिहारी, पुनश्च अहमिया, अन्ते ओडियाभाषायाः उत्पत्तिः भवति एव। तथैव इदानीं पश्चिमभारतस्य भाषा यदस्ति अस्माकं गुजराती, मराठी भाषायाः उत्पत्तिः कथं भवति, महाराष्ट्री प्राकृतं, महाराष्ट्री अपभ्रंश, तदुपरान्त मराठी भाषायाः उत्पत्तिः भवति। अत्र सौरसेनी पुनश्च अपभ्रंशी प्राकृतस्य एव कथं भवति अग्रे पश्यन्तु। सौरसेनी अपभ्रंश आसीत्। सौरसेनी अपभ्रंशस्य किं भवति, अत्र गुजराती भाषायाः उत्पत्तिः भवति। ईस्वीपूर्व 1100तमे राजस्थानी, पंजाबी, पुनश्च पश्चिमी हिंदी, तत्र खड़ीबोली, पुनश्च ब्रज एवं प्रकारेण भाषाद्वयस्य तत्र उत्पन्नं भवति एव। अतः एवं प्रकारेण कदाचित् भारतीयभाषाणाम् उत्पत्तिः भवति। एकवारं पश्यामः संस्कृतभाषायाः अवदानं भारतीयभाषा पुनश्च अन्य भारतीयभाषा नास्ति, अन्य विदेशी भाषाणां कृते कथम् अस्ति। हिन्दीभाषया एकः शब्दः अस्ति मा इति, तत्र तस्य मूलरूपं संस्कृते भवति मातृ इति। इदानीं मातृशब्दं पश्यतु, मातेर् इति भवति आङ्ग्लभाषा, लेटिन् भाषया। प्राचीन यूनानी भाषया मेतर् इति वदन्ति। आधुनिक जर्मन भाषया मुटर् इति वदन्ति। अंग्रेजी भाषया मदर् इति वदन्ति। पुनश्च आदिम हिंदी यूरोपीय जना वदन्ति मेतर् इति। पितृशब्दस्य अपि तथैव पातेर्, पातेर्, फाटर्, फादर्, फतेर्। भातृशब्दस्य अपि तथैव भ्रातृशब्दः अस्ति फ्राटर्,
फ्रेक्टर, बुडर, ब्रदर एवं प्रकारेण तत्र अपभ्रंशः भवति, अतः एतस्मिन् विषये अहम् अधिकं चर्चां न करोमि। अत्र पश्यन्तु, संस्कृतभाषे अस्ति इति शब्दः अस्ति क्रियापदं, लेटिन् भाषा भवति एस्ता, यूनानी भाषे एस्ति इति भवति, पुनश्च आधुनिक जर्मनी भाषा इष्ट इति भवति, अतः आङ्ग्ल आदिम हिन्दी यूरोपीय भाषाणाम् एस्ति इति एव आसीत्। अतः वक्तुं शक्नुमः एव सम्पूर्णरूपेण संस्कृतभाषातः एव अन्यभाषाः सृष्टिः भवन्ति इति। इदानीं पश्यन्तु, सामान्यरूपेण अत्र संस्कृत एतत्तु बहु आवश्यकमेव अस्ति, एतत्तु भवन्तः स्क्रीन्शाट् अपि नेतुम् अर्हन्ति एव, बहु उपादेयः अस्ति एव, बहु प्रश्नः एतस्मादेव आगच्छन्ति। संस्कृतस्य नामन् शब्दतः नामशब्दस्य उत्पत्तिः भवति ओडिया भाषया, जर्मनी भाषया नमिन् इति। तथैव संस्कृतस्य मातृशब्दात् माता शब्दस्य उत्पत्तिः भवति, जर्मनी भाषायां मुट्टेर्, इङ्ग्रजी भाषायां मदर् इति शब्दस्य उत्पत्तिः भवति। एवं प्रकारेण भवन्तः एतत् सम्पूर्णं सत्रं द्रष्टुम् अर्हन्ति, पितृशब्दस्य किं भवति, एतत् सर्वं बहु मूल्यम् अस्ति, द्रष्टुम् अर्हन्ति। अत्र अधिककालः अहं न स्वीकरोमि, अग्रे पश्यामः। संस्कृतभाषया अवदानम् अन्यभारतीयभाषाणां कृते कथम् अस्ति, यथा मानवः इति संस्कृतभाषा एकः शब्दः भवति मानवः, हिन्दीभाषया मानव इति आगच्छति, असमी मनुः, बंगाली मानुष, मेन इंग्लिश भाषया, गुजराती भाषा मानस, पुनश्च कन्नड़ भाषा मनुष्य इति आगच्छति। अन्य भाषासु विषयं न वदामि, भवन्तः तत् स्क्रीन्शाट् स्वीकुर्वन्तु, अन्यथा अहं PDF तु प्रेषयामि एव, चिन्ता मा करोतु। अतः भाषाणां विषये एव एतत् कश्चन अत्यन्त बहुमूल्य विषय आसीत् एव, यद् संस्कृतभाषातः एव अन्यभाषाः उत्पत्ति भवति, पुनश्च उत्पत्तयः सन्ति। केवलं संस्कृतभाषातः भारतीयभाषाः इति न, अन्यः वैदेशिकभाषाः अपि संस्कृतभाषातः एव उत्पत्तयः भवन्ति एव। इदानीं विश्वभाषायाः अवदानं संस्कृतक्षेत्रे किम् अस्ति, एतस्मिन् विषये सामान्यरूपेण चर्चां कृत्वा एव सत्रमिदं वयम् अद्य एव समापयामः। संस्कृतभाषया प्राचीनरूपं यदि वयं चर्चयामः, तत्र संस्कृतभाषायाः प्राचीनरूपं भवति छन्दः एव। तत्र अष्टाध्यायी रचयिता वयं तु जानीमः एव, व्याकरणशास्त्रस्य कश्चन महान् विद्वान् एव आसीत्, व्याकरणजनक अर्थात् ग्रामर् आफ् फादर् आफ् ग्रामर् इति अपि जनाः वदन्ति। अष्टाध्यायी रचयिता महर्षि पाणिनि वर्तन्ते। तस्य पाणिनेः व्याकरणस्य नाम अस्ति अष्टाध्यायी ग्रन्थ, अष्टाध्यायी अष्ट अध्यात्मक अस्ति, अतः तस्य नाम अस्ति अष्टाध्यायी। व्याकरणस्य यदि जन्म विषये पश्यामः चेत् प्रारम्भिकसमये आसीत् ऐन्द्रव्याकरण, तदनन्तरं चान्द्रव्याकरण, काशकुस्त्रव्याकरण, स्वटयनव्याकरण, साकल्य, पुनश्च एवं प्रकारेण एव व्याकरणस्य एव परम्परा चलति एव। तदुपरान्तं पश्यामः चेत् कुमारसम्भवं यदि एकवारं वयं पठामः, तत्र भारतस्य भौगोलिकस्थितिः एव दर्शयति। कालिदासस्य कुमारसम्भवं भवति, तत्र भारतस्य सम्पूर्णं भौगोलिकस्थितिं तत्र ते दर्शयन्ति। इदानीं वैदेशिकानां भारतसंस्कृति कृते किं, भारतस्य संस्कृतिसम्पर्के किं किम् अवदानमस्ति, तेषां विषये सामान्यरूपेण चर्चां कुर्मः। HM विल्सन् महोदय एव भवति भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा, प्रश्नं कदाचित् भवितुम् अर्हति, एतद् उक्ति, एषा उक्ति कस्य वर्तते, भवन्तः तत्र वक्तुम् अर्हन्ति HM विल्सन् महोदय वदति इति। परवर्ती बिन्दुः अस्ति, ऋग्वेदस्य सायणभाष्यस्य रचनाकारः कः, मार्क्स् मुलर् महोदय एव ऋग्वेदस्य सायणभाष्यस्य रचनां करोति। पुनश्च 1851 तमे वर्षे कश्चन MM विलियम् महोदयः संस्कृत इंग्लिश डिक्शनरी तस्मिन् काले एव इंग्रेजीजनानां शासनकाले एव रचनां करोति। 1783 तमे वर्षे एव कोल्कता मध्ये संस्कृतमहाविद्यालयस्य आङ्ग्लजनाः एव निर्माणं कुर्वन्ति। पुनश्च चार्ल्स विल्किन् महोदयः एव 1785 तमे वर्षे श्रीमद्भगवद्गीता पुनश्च हितोपदेशस्य एव अनुवादं कुर्वन्ति। वैदेशिकाः सन्ति, एते तु भारतीयाः न सन्ति, वैदेशिकाः संस्कृतस्य महत्त्वं ज्ञात्वा तेषाम् अवदानं किम् अस्ति तस्मिन् विषये वदामि। 1789 तमे वर्षे सार् जोन्स् महोदयः अभिज्ञानशाकुन्तलस्य आङ्ग्ल अनुवादं कुर्वन्ति। पुनश्च आङ्ग्ल अभिज्ञानशाकुन्तलस्य जर्मनी भाषा अनुवादः 1791 तमे वर्षे एव जज् फास्टन् महोदयः करोति। पुनश्च जर्मनी संस्कृतशब्दकोशः 1852 तमे वर्षे एव निर्माणं भवति, जर्मनी प्रदेशे चलति एव। इदानीं केचन प्रश्नानां विषये चर्चां कुर्मः। संस्कृतस्य नामन् शब्दः जर्मनीयभाषायां किं,
प्रश्न बहु सरलः एव अस्ति। संस्कृतस्य नामन् शब्दः जर्मन् भाषाणां किं भवति इति प्रश्नः अस्ति एव। सुसम्यक् उत्तरम् अत्र भवति नाम्नि इति भवति। अत्र सम्यक् जर्मनी भाषायां नाम्नि इति एव वदन्ति। शुद्धम् उत्तरम् अस्ति। यदि अन्यविकल्पानां विषये पश्यामः, नाम्नि ऐ यदि आगच्छति चेत् लाटिन् भवति, पुनश्च NAME आगच्छति चेत् इङ्ग्राजि भवति, नाम इति आगच्छति चेत् ओडिया भवति। अतः जर्मनी भाषया नाम्नि इ आगच्छति, लाटिन् भाषया ऐ आगच्छति, पुनश्च नेम् आङ्ग्लभाषया, ओडिया भाषया नाम इति भवति एव। मार्क्स् मुल्लर् 1857 तमख्रीष्टाब्दे कस्य प्रकाशनं कृतं? ऋग्वेद, यजुर्वेद, सामवेद, अथर्ववेदस्य। सरलः प्रश्नः एव वर्तते। एतस्य समीचीनम् उत्तरं भवति ऋग्वेदस्य एव, ऋग्वेदस्य एव अनुवादम् 1857 तमे वर्षे एव मार्क्स् मुल्लर् महोदयः करोति। नाम इत्यस्य इङ्ग्राजिरूपं किम्? अत्यन्तः सरलः प्रश्नः एव अस्ति। NAME नैम् एव भवति। परवर्ती समये प्रश्नः अस्ति, त्रिभाषासूत्रं कस्मिन् वर्षे प्रणीतम्? अत्यन्तः सरलः प्रश्नः अस्ति। त्रिभाषासूत्रस्य प्रकाशनम् आरम्भः कस्मिन् वर्षे भवति, प्रणीतं भवति? 1956 तमवर्षे एव त्रिभाषासूत्रस्य प्रणयनं भवति। परवर्ती प्रश्नः अस्ति, भारतस्य प्रतिष्ठे द्वे इति वाक्यं कः उक्तवान्? एकवारं पूर्णं वाक्यं चिन्तयन्तु। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा, एतद् वाक्यं वदति अस्माकं HM विल्सन् महोदय एव भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा एतद् वाक्यं वदति। परवर्ती प्रश्नं पश्यन्तु। भाषापरिवारस्य शतं वर्गमध्ये अन्तर्भुक्ता अस्ति। भाषापरिवारस्य शतं वर्गमध्ये का भाषा अन्तर्भुक्ता अस्ति इति प्रश्नः अस्ति एव। जर्मनी, ग्रीक, इङ्ग्रजी, इरानी। अत्र सम्यक् उत्तरं भवति इरानी भाषा अस्ति। यतोहि शतं वर्गः केण्टं वर्गः अस्ति। केण्टं वर्गमध्ये जर्मनी भाषा, ग्रीक भाषा, इङ्ग्रजी भाषा आगच्छति। इरानी भाषा एव भाषापरिवारस्य शतं वर्गे आगच्छति। संस्कृतभाषायाः प्राचीनतमं रूपं किम् अस्ति? अत्यन्तः सरलः प्रश्नः अस्ति। संस्कृतभाषायाः प्राचीनं रूपम् अस्ति छन्दः एव। अधिकं चर्चां न करोमि, यतोहि भवन्तः एतेषां प्रश्नानाम् उत्तरं जानन्ति इति धिया। परवर्ती प्रश्नः अस्ति, कस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा? भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा HM विल्सन् महोदय एतद् वाक्यं वदति। आर्यभाषा मध्ये अन्तर्भुक्ता अस्ति तेलुगु, तमिळ्, ओडिया, कन्नड। सरलः प्रश्नः अस्ति। सम्यक् उत्तरं भवति ओडिया भाषा। यतोहि आर्यभाषायाः अन्तर्भुक्ता भवति तेलुगु, तमिळ्, कन्नड भाषाः। दक्षिणभारतीयभाषाः एताः भाषाः द्राविडभाषायाः अन्तर्भुक्ता सन्ति एव। 1785 मिते वर्षे गीतायाः आङ्ग्ल अनुवादं कः कृतवान्? अत्र सम्यक् उत्तरं भवति चार्ल्स् विल्किन्स् महोदयः। 1785 तमे वर्षे एव श्रीमद्भगवद्गीता पुनश्च हितोपदेशस्य एव अनुवादं करोति। मित्राणि, एते एव केचन अद्यतन अत्यन्तपरीक्षा उपयोगिनः प्रश्नाः आसन्, पुनश्च अत्यन्तं महत्त्वपूर्णसत्रम् आसीत्। आशा करोमि भवन्तः अपि एतत् सत्रं सम्पूर्णरूपेण सुसम्यक् रूपेण अधीतवन्तः। कक्षानिमित्तं वयम् एकरूप्यकाणि अपि न स्वीकुर्मः, अतः भवन्तः वृथया धनानि व्ययं मा कुर्वन्तु। मिलामः मित्राणि पुनः एकवारं। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि।